वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरात् आगतवान्। हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अद्य मया तरप्तमपौघः इति सूत्रमधिकृत्य बहुगणवतुडति संख्या इति सूत्रस्य प्रथमम् अंशम् अधिकृत्य च अध्याप्यते। अनयोः द्वयोः अंशयोः एते मुख्याः अंशाः वर्तन्ते। क्रमशः अहं वदामि। तरप्तमपौघः इति सूत्रस्य अर्थः। तरप्रत्ययः केन सूत्रेण विहितः इत्युक्तौ द्विवचन विभद्योपपदे तरबीयसुनौ इति सूत्रेण तरप्रत्ययः विहितः। अतिशायने तमभिष्ठनौ इति सूत्रेण तमप्रत्ययः विहितः। अनयोः तरप्तमपोः घसंज्ञा। घसंज्ञायां नदीतरे प्रतिषेधः इति वार्तिकम्। घसंज्ञायां नदीतरे प्रतिषेधः इति द्वितीयं वार्तिकम्। अप्रतिषेधः इति द्वितीयवार्तिके पदच्छेदः। तरग्रहणं ह्यौपदेशिकम् इति समाधानवार्तिकम्। अथवा अस्त्वस्य घसंज्ञा इति घसंज्ञा सद्भावेऽपि न दोषः इति प्रतिपाद्यते। एतावता तरप्तमपौघः इति सूत्रार्थः सम्पन्नः। अनन्तरं बहुगणवतुडति संख्या इति सूत्रस्य अर्थः। संख्यासंज्ञायां संख्याग्रहणं संख्यासंप्रत्ययार्थम् इति वार्तिकम्। इतरथा ह्यसंप्रत्ययो अकृत्रिमत्वाद्यथा लोके इति अनन्तरं वार्तिकं। कृत्रिमाकृत्रिमन्यायः प्रदर्शितः। कृत्रिमाकृत्रिमन्यायाङ्गीकारे नदीपौर्णमास्याग्रहायणीभ्यः इत्यत्र दोषः आशङ्क्यते, वारणं च क्रियते। एवं नदीभिश्च इत्यत्रापि दोषः आशङ्क्यते, वारणं च क्रियते। इदानीम् अस्य पाठस्य उपोद्घातः संग्रहेण मया उच्यते। तरप्तमपौघः इति तरप्रत्ययस्य तमप्रत्ययस्य घसंज्ञा विहिता। अतिशायने तमविष्ठनौ इति यः तमप्रत्ययः, द्विवचन विभद्योपपदे तरबीयसुनौ इति यः तरप्रत्ययः, उभयोरपि पकारेत्संज्ञकत्वम् इति अस्माभिः भावनीयम्। अनयोः पित्संज्ञकयोः तरप्तमपोः घसंज्ञा इति। घसंज्ञायां नदीतरे प्रतिषेधः इति वार्तिकम् आरब्धम्। नदीतर शब्दे तर शब्दस्य परत्वात् नदी शब्दस्य ह्रस्वापत्तिः दोषः आशङ्क्यते। कथम्? यदि तर इत्यस्य तरप्तमपौघः इति घसंज्ञा स्यात् तर्हि घसंज्ञकस्य परत्वात् घरूपकल्पेत्यादि सूत्रेण नदी शब्दस्य ह्रस्वापत्तिः दोषः इत्युक्तौ तत्र समाधानवार्तिकं घसंज्ञायां नदीतरे अप्रतिषेधः इति। नदीतरे घसंज्ञायाः प्रतिषेधः नैव वक्तव्यः, आवश्यकता नास्ति इति। तर्हि नदीतरे घसंज्ञायाः प्रतिषेधः यदि नोच्यते तर्हि कथं घसंज्ञायां कथं ह्रस्वापत्तिः वार्यते इत्युक्तौ अत्रेदं समाधानं
तरब्ग्रहणं हि औपदेशिकम् इति समाधानम्। तरब्ग्रहणं हि औपदेशिकं नाम औपदेशिकस्य तरपः ग्रहणं तरप्तमपोघः इति सूत्रे क्रियते। यौ तरप्रत्यय तमप्रत्ययौ विहितौ पाणिनिसूत्राभ्यां तयोरेव औपदेशिकत्वं, तयोरेव घसंज्ञा। नदीतरे तरा इत्यस्य औपदेशिकत्वं नास्ति इति कृत्वा अत्र घसंज्ञायाः प्रसक्तिरेव नास्ति, अतः प्रतिषेधः नावश्यकः। अथवा अस्त्वस्य घसंज्ञा, नदीतरे तरशब्दस्य घसंज्ञा भवतु नाम अयि भोः घसंज्ञायां घरूपकल्पे इत्यादि सूत्रेण ह्रस्वापत्तिः उक्ता किल इत्युक्तौ न दोषः। समानाधिकरणेषु घादिषु परेषु ह्रस्वः इति अर्थः उच्यते घरूपकल्पे इत्यादि सूत्रस्य। अत्र नद्याः तरः नदीतरः इति वैयधिकरण्यम् अस्ति। एकस्य षष्ठीविभक्ति प्रयोगः, अपरस्य प्रथमा विभक्ति प्रयोगः। एवञ्च समानाधिकरण घसंज्ञकस्य परत्वाभावात् ह्रस्वापत्तिः नास्ति इति। अनन्तरं बहुगणवतुडति संख्या इति सूत्रमधिकृत्य विचारः प्रवृत्तः। प्रथमतः अस्य सूत्रस्य अर्थः विवृतः। बहुशब्दस्य गणशब्दस्य वतुप्रत्ययान्तस्य डतिप्रत्ययान्तस्य च संख्यासंज्ञा स्यात् इति सूत्रस्य अर्थः। अयि भोः यदि एतेषामेव यदि संख्यासंज्ञा उच्येत तर्हि एकाधिकायाः संख्यायाः संख्याप्रदेशेषु कथं ग्रहणं? तदेव आशंक्यते वार्तिककारैः। संख्यासंज्ञायां संख्याग्रहणं संख्यासंप्रत्ययार्थं बहुगणवतुडति संख्या इति संख्यासंज्ञायां संख्याग्रहणं कर्तव्यं। कुतः? संख्यासंप्रत्ययार्थम्। एकाधिकायाः संख्यायाः तत्तत् विधिप्रदेशेषु संख्याप्रदेशेषु संख्याव्ययादेर्ङीप् इत्यादि सूत्रेषु एकाधिकायाः संख्यायाः ग्रहणं यथा स्यात् इत्यर्थं संख्यासंज्ञायां संख्याग्रहणं कर्तव्यम्। इतरथा ह्यसंप्रत्ययो अकृत्रिमत्वाद्यथा लोके। अन्यथा कृत्रिमाकृत्रिमयोः कृत्रिमस्यैव कार्यसंप्रत्ययः इति न्यायात् अकृत्रिमस्य एकादिशब्दस्य संख्याप्रदेशेषु ग्रहणं न स्यात्। अतः एकादिशब्दानामपि संख्याप्रदेशेषु ग्रहणसिद्ध्यर्थं संख्यासंज्ञायां संख्याग्रहणं कर्तव्यम्। अयि भोः कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसंप्रत्ययः यदि न्यायः अङ्गीक्रियते तर्हि नदी पौर्णमासी आग्रहायणीभ्यः इत्यत्र दोषः भवति। नदी शब्देन यदि यूस्त्रियाख्यो नदी इति ईदुदन्तौ नित्यस्त्रीलिङ्गौ नदीसंज्ञकौ स्तः इति यदि कृत्रिमा संज्ञा स्वीक्रियते चेत् कथम् इति प्रश्ने पौर्णमासी आग्रहायणी ग्रहणसामर्थ्यात् कृत्रिमस्य ग्रहणं नास्ति इति समाधानं तत्र उक्तम्। अनन्तरं नदीभिश्च इत्यत्र नदीपदेन कृत्रिमसंज्ञायाः यूस्त्रियाख्यौ इति सूत्रविहितायाः ग्रहणं कुतो नास्ति इति प्रश्नस्यापि बहुवचननिर्देशात् न भविष्यति इति समाधानम् उक्तम्। एते विषयाः संग्रहेण मया प्रोक्ताः। तत्तदंशनिरूपणावसरे विवरणेन मया ते अंशाः प्रतिपाद्यन्ते। तरप्तमपौ घः इति सूत्रं तरप्च तमप्च तरप्तमपौ इति इतरेतरयोगद्वन्द्वः। तरप्रत्ययस्य तमप्रत्ययस्य च घसंज्ञा भवति इति सूत्रस्य अर्थः। अतिशायने तमभिष्ठनौ इति सूत्रेण अतिशय विशिष्टार्थवृत्तेः स्वार्धे
तमप् इष्ठञ्च प्रत्ययौ स्याताम् इति सूत्रस्य अर्थः। अयमेषाम् अतिशयेन आढ्यः इत्यर्थे आढ्यतमः इति रूपं भवति। एवम् अयमेषाम् अतिशयेन लघुः इत्यर्थे लघुतमः इत्यादि रूपाणि भवन्ति। एवं द्विवचन विभक्त्योपपदे तरबीयसुनौ इति सूत्रेण तरप्रत्ययः ईयसुन् प्रत्ययश्च विहितौ। द्वयोरेकस्य अतिशये विभक्तव्ये च उपपदे सुप्तिङन्तात् एतौ प्रत्ययौ स्तः इति सूत्रस्य अर्थः। अयमनयोः अतिशयेन लघुः इत्यर्थे लघुतरः लघीयान् इत्यादि रूपाणि भवन्ति। इदानीम् अतिशायने तमविष्ठनौ इति सूत्रेण विहितस्य तमपः द्विवचन विभज्योपपदे तरबीयसुनौ इति सूत्रेण विहितस्य तरपश्च घसंज्ञा भवति इति सूत्रस्य अर्थः सम्पन्नः। अत्र कश्चन विचारः प्रवर्तते। एतौ द्वौ प्रत्ययौ तकारादि पित्संज्ञकौ च एवञ्च लाघवात् आतिशायनिक प्रकरणे एव तादीघः पितौघः इति पठितुं शक्यते किल। किमर्थं गुरुभूतन्यासः तरप्तमपौघः इति सूत्रं रचितम् इत्युक्तौ अनेन सूच्यते स्वार्थेपि तरप् अस्ति इति। अतएव लोपश्च बलवत्तरः अल्पाच्तरम् इत्यादि रूपाणि सिद्ध्यन्ति इति प्रदीपोद्योतयोः प्रयोजनमुक्तम्। एवं रीत्या स्वार्धे तरप् अस्ति तस्यापि घसंज्ञा भवति चुक्तत्वात् उच्चैरेव उच्चैस्तरामिति। तत्र उच्चैस्तरा इत्यत्र तरशब्दस्य घसंज्ञा सद्भावादेव किमेत्तिङव्यय घादाम्वद्रव्य प्रकर्षे इति सूत्रेण आम् प्रत्ययः सिद्धो भवति उच्चैस्तरामिति रूपं सिद्धं भवति। एवं रीत्या तरप्तमपौघः इति सूत्रस्य सामान्यतः अर्थः भवतां सौकर्याय मया विवृतः। इदानीम् इदं वार्तिकं प्रवर्तते घसंज्ञायां नदीतरे प्रतिषेधः इति। घसंज्ञायां नदीतरे तरशब्दस्य घसंज्ञा प्रतिषेधः वक्तव्यः इति। नद्यास्तरः इति विग्रहे नदी शब्दे उपपदे तत्र त्रु-प्लवनतरणयोः इत्यस्मात् धातोः रुदोरप् इति सूत्रेण अप्रत्यये त्रु अ इति जाते सार्वधातुकार्धधातुकयोः सूत्रेण गुणे तरशब्दः निष्पन्नो भवति। अत्र रुदोरप् इति सूत्रेण अप्रत्ययः कृतः। अयं विषयः भवद्भिः स्मर्तव्यः। अतः पकार सम्बन्धेन अयं तरप् भवति। एवञ्च अस्य तरपः अथवा तरशब्दस्य तरप्तमपौघः इति घसंज्ञा प्राप्नोति। अत्र इदं समाधानम् उक्तं वार्तिककारैः घसंज्ञायां नदीतरे अप्रतिषेधः इति वार्तिकम्। नदीतरे तरशब्दस्य घसंज्ञा प्रतिषेधः
नैव वक्तव्यः। तर्हि घसंज्ञा कथं वार्यते, घसंज्ञा प्रयुक्त कार्यञ्च कथं वार्यते इति इदानीं विचारणीयम् अस्ति। घसंज्ञायां नदीतरे अप्रतिषेधः इति वार्तिकम् आरब्धं किल, अर्थात् नदीतरे तरशब्दस्य प्रतिषेधः नैव वक्तव्यः इति। तर्हि नदीतरे तरशब्दस्य घसंज्ञावारणं कथं भवति इत्युक्तौ समाधानवार्तिकम् उच्यते तरग्रहणं ह्यौपदेशिकम् इति। तरग्रहणम् औपदेशिकम् इति। उपदेशे भवः इत्यर्थे औपदेशिकम् इति शब्दस्य निष्पत्तिः औपदेशिकः इति भवति। उपदेशे भवः इत्यर्थे तरग्रहणम् इत्युक्तत्वात् औपदेशिकम् इत्युक्तम्। तरग्रहणं हि औपदेशिकम् इति। औपदेशिकस्य तरपः ग्रहणम् इति। तत्र द्विवचन विभद्योपपदे तरबीयसुनौ इति सूत्रेण विहितः यः तरप् सः औपदेशिकः। न च एषः नदीतरे तरशब्दः उपदेशे तरप् शब्दः। अतः अत्र घसंज्ञायाः प्राप्तिरेव नास्ति। एतच्च वार्तिकं तरग्रहणं ह्यौपदेशिकम् इति वार्तिकञ्च नैव वक्तव्यम्। इह हि व्याकरणे सर्वेष्वेव सानुबन्धकग्रहणेषु रूपमाश्रीयते यत्रास्य एतद्रूपम् इति। रूपनिर्ग्रहश्च शब्दस्य नान्तरेण लौकिकं प्रयोगम्। लौकिकप्रयोगे च अनुबन्धानां प्रयोगः न दृश्यते। अतः कश्चन द्वितीयः प्रयोगः उपास्यते। कोसौ इत्युक्तौ उपदेशः इति। उपदेशे अतिशायने तमभिष्ठनौ इत्यत्र तमपि दृश्यते। द्विवचन विभज्योपपदे तरबीयसुनौ इत्यत्र तरप् दृश्यते। अतः तस्य घसंज्ञा इति। भाष्ये यत्र अस्य एतद् रूपम् इति, यत्र अस्य तरप् तमप् इति च रूपं दृश्यते तत्र इति। न चैष उपदेशे तरप् शब्दः, नदीतरे यः तरशब्दः अस्ति सः उपदेशे तरप् शब्दः नास्ति। अस्य तरप्त्वं काल्पनिकम्। रुदोरपु इति अप्रत्ययकरणेन अत्र तरप्त्वम् अनुमीयते, आनुमानिकम् इदं तरप्त्वम्। अतः अस्य तरपः आनुमानिकस्य अग्रहणात् औपदेशिकस्येव ग्रहणात् नदीतरे घसंज्ञायाः प्राप्तिरेव नास्ति। अतः घसंज्ञायाः प्रतिषेधः नैव वक्तव्यः। अथवा नदीतरे तरशब्दस्य घसंज्ञा अस्तु नाम प्रतिषेधः न क्रियते। अयि भोः, नदीतरे तरशब्दस्य यदि घसंज्ञा स्यात् तर्हि घरूपकल्पचेलड्ब्रुव गोत्रमतः तेषु ञोनेकाचो ह्रस्वः इति सूत्रेण नदीशब्दस्य ह्रस्वापत्तिः। तथा हि भाषितपुंस्कात् यो ङी तदन्तस्य अनेकाचः ह्रस्वः स्यात् घ रूप
కల్పప్రత్యయేషు పరేషు చేలడాదిషు ఉత్తరపదేషు పరేషు. అత్ర నదీతరే తరశబ్దస్య యది ఘసౌజ్ఞా స్యాత్ తదా ఘసౌజ్ఞకస్య పరత్వేన ఘరూపకల్పేత్యాది సూత్రేణ హ్రస్వాపత్తిః దోషః ఇత్యుక్తౌ ఇదం సమాధానం ఉచ్యతే. అయి భోః ఘరూపకల్పేత్యాది సూత్రస్య బ్రాహ్మణితర బ్రాహ్మణితమా ఇత్యాదీని ఉదాహరణాని. తత్ర ఆతిశాయనిక తరప్రత్యయః తమప్రత్యయశ్చ స్వార్థికః. అతః తత్ర సమానాధికరణ ఘసౌజ్ఞక పరత్వం వర్తతే. తత్ర ఘరూపకల్పేత్యాది సూత్రేణ బ్రాహ్మణీతర బ్రాహ్మణీతమ ఇత్యత్ర హ్రస్వే బ్రాహ్మణితర బ్రాహ్మణితమ ఇత్యాది రూపాణి భవంతి. ప్రకృతే నద్యాః తరః ఇది విగ్రహే రుదోరప్ ఇతి సూత్రేణ అప్రత్యయే నదీతర శబ్దః నిష్పన్నః. అయం తరశబ్దః సమానాధికరణః నాస్తి. భిన్న విభక్త్యోః ఇదం శబ్దద్వయం వర్తతే. అతః సమానాధికరణ ఘసౌజ్ఞకస్య పరత్వాభావాత్ సమానాధికరణేషు ఘాదిషు హ్రస్వః ఇతి వ్యాఖ్యానకరణాత్ ప్రకృతే హ్రస్వాపత్తిః నాస్తి. అయి భోః నదీతరా ఇత్యత్ర షష్ఠీ తత్పురుషः న క్రియతే కింటు నదీ చాసౌ తరశ్చ ఇది విగ్రహः క్రియతే. ఏవంచ సమానాధికరణ తరశబ్దస్య పరత్వాత్ ఘరూపకల్పేత్యాది సూత్రేణ హ్రస్వः కుతో న భవతి? ఘసౌజ్ఞాయాం దోషः అస్తి కిల? అథవా అస్త్వస్య ఘసౌజ్ఞా ఇది కథం వక్తుం శక్యతే ఇత్యుక్తౌ ఇదం సమాధానం. ఘరూపకల్పేత్యాది సూత్రే సమానాధికరణేషు స్త్రీలింగేషు ఘాదిషు పరేషు ఇది వదామః. అత్ర తరశబ్దస్య స్త్రీలింగే అభావాత్ నాస్తి దోషః. అవశ్యం చైతదేవం విజ్ఞేయం నామ సమానాధికరణేషు స్త్రీలింగేషు ఘాదిషు పరేషు ఇది అవశ్యం వక్తవ్యం. అన్యథా మహిషీ రూపమివ బ్రాహ్మణీ రూపమివ ఇత్యత్రాపి రూపప్రత్యయస్య పరత్వాత్ అత్రాపి హ్రస్వాపత్తిః దోషః. స్త్రీలింగేషు ఘాదిషు ఇత్యుక్తౌ అత్ర స్త్రీలింగ శబ్దస్య పరత్వాభావాత్ హ్రస్వాపత్తిః నాస్తి. అతః నదీతరే ఘసౌజ్ఞాయాం సత్యామపి న కోపి దోషః. ఇదానీం బహుగణవతుడతి సంఖ్యా ఇది సూత్రమధికృత్య అర్థः మయా ఉచ్యతే. సిద్ధాంతకౌముద్యాం కతి ఇతి శబ్దనిరూపణావసరే ఇయం సంఖ్యాసంజ్ఞా ఉక్తా. కిం శబ్దాత్ డతి ప్రత్యయే కిమస్ సంఖ్యాపరిమాణే డతి చ ఇది సూత్రేణ డతి ప్రత్యయే టేః ఇది సూత్రేణ టిలోపే కతి శబ్దే నిష్పన్నే కతి శబ్దాత్ తద్ధితాంతాత్ జస్ ప్రత్యయే కతి జస్ ఇతి స్థితే ఇదానీం బహుగణవతుడతి సంఖ్యా ఇతి సూత్రేణ డతి ప్రత్యయాంతస్య కతి శబ్దస్య సంఖ్యాసంజ్ఞాయాం డతి చ ఇతి సూత్రేణ డత్యంతా సంఖ్యా షట్సంజ్ఞా స్యాత్ ఇతి కతి శబ్దస్య షట్సంజ్ఞాయాం షడ్భ్యో లుకు ఇతి సూత్రేణ జసః లుకి కతి ఇతి రూపం నిష్పన్నం భవతి. అత్ర
बहुगणवतुडति संख्या इत्यत्र बहुगणवतुडति संख्या इति पदद्वयम्। बहुश्च गणश्च वतुश्च डतिश्च एतेषां समाहारः बहुगणवतुडति इति। बहुशब्दस्य गणशब्दस्य वतुप्रत्ययान्तस्य डतिप्रत्ययान्तस्य च संख्यासंज्ञा स्यात् इति सामान्यतः सूत्रस्य अर्थः। अस्मिन् सूत्रे बहुगणशब्दौ संख्यावाचकौ गृह्येते न तु संघवैपुल्यवाचकौ। कुतः? संख्यायते अनया इति संख्या इति अन्वर्थसंज्ञाकरणात् महासंज्ञाकरणात् संख्यावाचकयोरेव ग्रहणं न तु संघवैपुल्यवाचकयोः। एवं वतुप् प्रत्ययः यत् तदेतेभ्यः परिमाणे वतुपु इति वतुप् प्रत्ययः अत्र स्वीक्रियते। एवं वतुपा साहचर्यात् डतिरपि तथित प्रत्ययः स्वीक्रियते। किमः संख्यापरिमाणे डति च इति तथितः स्वीक्रियते न तु भातेर्डवतुः इति कृत्प्रत्ययः। सूत्रे बहुगणवतुडति इति वतु इति उकारानुबन्धकरणात् तेन तुल्यं क्रिया चेद्वतिः इति इकारानुबन्धकः वतिप्रत्ययः नैव स्वीक्रियते इत्यपि संभावनीयम्। एवञ्च तादृश वतुप्रत्ययान्तस्य डतिप्रत्ययान्तस्य च संख्यासंज्ञा स्यात् इत्यपि सूत्रार्थः। अयि भोः, संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति। अयञ्च संख्यासंज्ञाविधिः। कथं तदन्तग्रहणं? वतुप्रत्ययान्तस्य डतिप्रत्ययान्तस्य इत्यर्थः कथं लभ्यते इति। इदं समाधानं केवलयोः वतुडतिप्रत्यययोः प्रयोगाभावात् अत्र संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा न प्रवर्तते। किन्तु प्रत्ययग्रहणे यस्मात् सहितः तदादेस्तदन्तस्य ग्रहणमिति तदन्तग्रहणपरिभाषा एव प्रवर्तते। अतः वतुप्रत्ययान्तस्य डतिप्रत्ययान्तस्य च ग्रहणम्। एवञ्च संख्यावाचक बहुशब्दस्य संख्यावाचक गणशब्दस्य वतुप्रत्ययान्तस्य डतिप्रत्ययान्तस्य च संख्यासंज्ञा स्यात् इति सूत्रस्य अर्थः। इदानीम् इदं वार्तिकं प्रवर्तते संख्यासंज्ञायां संख्याग्रहणं संख्यासंप्रत्ययार्थम् इति। बहुगणवतुडति संख्या इति संख्यासंज्ञायां संख्याग्रहणं कर्तव्यम्। अर्थात् एवं सूत्रं फलति बहुगणवतुडति संख्याः संख्या इति। यथा बहुगणादीनां संख्यासंज्ञा भवति एवं एकादि संख्यावाचकानामपि संख्यासंज्ञा भवति इति। किं प्रयोजनम् इत्युक्तौ वार्तिककारैः उच्यते संख्यासंप्रत्ययार्थम्। संख्यावंश्येन संख्याव्ययादेः ङीप् इत्यादि संख्याप्रदेशेषु एकादिकायाः संख्यायाः संख्या इत्येष संप्रत्ययः यथा स्यात् इत्येवमर्थम् एकादिशब्दानामपि संख्यासंज्ञा यथा स्यात् इत्येवमर्थं संख्यासंज्ञायां संख्याग्रहणं कर्तव्यम्। अयि भोः, लोके एकादिका संख्या लोके संख्येति प्रतीता वर्तते। तेनैव संख्यावंश्येन
संख्याव्ययादेर्ङीप् इत्यादि संख्याप्रदेशेषु एकाधिकायाः संख्यायाः संख्यासंप्रत्ययो भविष्यत्येव। किमर्थं संख्यासंज्ञायां संख्याग्रहणं कर्तव्यम् इत्युक्तौ एवमपि, अर्थात् एकाधिका संख्या यद्यपि लोके संख्येति प्रतीता तथापि संख्यासंज्ञायां संख्याग्रहणं कर्तव्यमेव। किमर्थम् इत्युक्तौ अनन्तर विषये मया उच्यते। इतरथा ह्यसंप्रत्ययो अकृत्रिमत्वाद् यथा लोके इति वार्तिकम्। इतरथा हि अक्रियमाणे हि संख्याग्रहणे असंप्रत्ययः, अर्थात् संख्याप्रदेशेषु एकाधिकायाः संख्यायाः संख्या इत्येष संप्रत्ययः न स्यात्। कुतः? अकृत्रिमत्वात्। बह्वादीनां कृत्रिमा संज्ञा बहुगणवतुडति संख्या इति सूत्रेण विधानात्। एकादीनां तु अकृत्रिमा संज्ञा, अर्थात् केनापि सूत्रेण अविधानात्। कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसंप्रत्ययः इति परिभाषा। यत्र कृत्रिमस्य अकृत्रिमस्य उभयोः प्रसक्तिः तत्र कृत्रिमे एव कार्यसंप्रत्ययः भवति इति परिभाषा। तत्र उदाहरणं यथा लोके इति, तद्यथा गोपालकमानया कटजकमानया इति केनचित् प्रयुक्तम्। तत्र यस्य गोपालकः इति संज्ञा, यस्य कटजकः इति संज्ञा स एव आनीयते खलु, न तु यः गाः पालयति, यो वा कटे जातः सः नैव आनीयते। तत्र कृत्रिमस्य गोपालकसंज्ञकस्य कटजकसंज्ञकस्यैव ग्रहणं, न तु अकृत्रिमस्य यः गाः पालयति, यो वा कटे जातः तस्य ग्रहणं नास्ति। एवञ्च संख्याप्रदेशेषु अनया परिभाषया बह्वादीनामेव ग्रहणं स्यात्। अतः एकादीनामपि ग्रहणसिद्ध्यर्थं संख्यासंज्ञायां संख्याग्रहणं कर्तव्यम्। ननु कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसंप्रत्ययः इति परिभाषा अङ्गीकृता किल, तदानीम् एकः दोषः इदानीं प्रस्तूयते। नदी पौर्णमास्याग्रहायणीभ्यः इति सूत्रम्। नद्यादिशब्दान्तेभ्यः अव्ययीभावेभ्यः वा टच् स्यात् इति सूत्रार्थः। उपनदम् उपनदी, उपपौर्णमासम् उपपौर्णमासी, उपाग्रहायणम् उपाग्रहायणी इति रूपाणि भवन्ति। इदानीं नदी पौर्णमास्याग्रहायणीभ्यः इति सूत्रे नदी शब्देन यूस्त्र्याख्यो नदी इति कृत्रिमनदीसंज्ञकस्य ग्रहणं कुतो न स्यात्। यूस्त्र्याख्यो नदी इत्यस्य अयमर्थः यूदूदन्तौ नित्यस्त्रीलिङ्गौ नदीसंज्ञौ स्तः इति। परन्तु तस्मिन् सूत्रे कृत्रिमस्य ग्रहणं नास्ति, केवलं नदीशब्दस्य इति सिद्धान्तः। कथं वार्यते कृत्रिमसंज्ञायाः ग्रहणं कथं वार्यते इत्युक्तौ पौर्णमास्याग्रहायणी ग्रहणसामर्थ्यात् कृत्रिमस्य ग्रहणं नास्ति इति ज्ञाप्यते। यदि कृत्रिमसंज्ञायाः ग्रहणं स्यात् तर्हि पौर्णमासी शब्दः आग्रहायणी शब्दः कृत्रिम नदीसंज्ञकः इति कृत्वा नदी इत्यनेनैव पौर्णमासी शब्दस्य आग्रहायणी शब्दस्य च ग्रहणसम्भवे तयोर्ग्रहणं व्यर्थं सत् ज्ञापयति। अस्मिन् सूत्रे नदीशब्देन कृत्रिमस्य ग्रहणं नास्ति इति भवतु। कृत्रिमस्य ग्रहणं वारितं, परन्तु नदीशब्देन स्वरूप
नदी शब्दस्य इति कुतः उच्यते? गंगा यमुनादि नदी विशेषेभ्यः अपि अयं टच् प्रत्ययः प्राप्नोति इत्युक्तौ तथा नैव वक्तव्यम्। अव्ययीभावे शरत्प्रभृतिभ्यः इति शरदादिगणे विपाश शब्दः पठ्यते। तादृश विपाश शब्द पाठ एव ज्ञापकः न नदी विशेषेभ्यः टच भवति इति। यदि नदी पौर्णमासी आग्रहायणीभ्यः इति सूत्रे नदी शब्देन नदी विशेषाणां यदि ग्रहणं स्यात् तर्हि विपाश शब्दस्यापि नदी विशेषवाचकत्वात् तस्मादपि टच प्रत्यय सिद्धौ। तत्र टच प्रत्यय सिद्ध्यर्थं शरदादिगणे विपाश शब्द पाठः व्यर्थः स्यात्। अतः नदी पौर्णमासी इत्यादि सूत्रे नदी विशेषाणां ग्रहणं नास्ति। एवञ्च कृत्रिमाकृत्रिम न्याय स्वीकारेपि न कोऽपि दोषः। कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति न्यायः यदि अङ्गीक्रियते तर्हि अपरः दोषः इदानीम् आशङ्क्यते नदीभिश्च इत्यत्र। नदीभिश्च इति सूत्रस्य अयमर्थः नदीभिः संख्या समस्यते सोऽव्ययीभावः इति। समाहारे चायमिष्यते इति वार्तिकमत्र वर्तते, अतः समाहारे एव अयम् अव्ययीभावः भवति। सप्तगङ्गम् इत्युदाहरणं। सप्तानां गङ्गानां समाहारः सप्तगङ्गम् इति। एवं द्वियमुनं द्वयोः यमुनयोः समाहारः द्वियमुनम् इति। अत्र नदीभिश्च इति सूत्रे नदी शब्देन कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति यूस्त्रियाख्यौ नदी इति ईदूदन्तौ नित्यस्त्रीलिङ्गौ नदीसंज्ञौ स्तः इति तादृश कृत्रिम नदीसंज्ञकस्यैव ग्रहणं स्यात् किल इति पूर्वपक्षः। समाधानमिदम् अत्र नदीभिश्च इति सूत्रे कृत्रिमाकृत्रिमन्यायः न प्रवर्तते इति। कुतः? बहुवचननिर्देशात् न कृत्रिमस्य ग्रहणम् इति। नदीभिः इति बहुवचननिर्देशः तत्र कृतः। अन्यथा यदि कृत्रिमसंज्ञाया एव ग्रहणं स्यात् तर्हि आण्नद्याः इत्यत्र यथा नद्याः इति प्रयोगः एवमेव नदीभिश्च इत्यत्रापि एकवचनेनैव नद्या इति एकवचनेनैव प्रयोगे संभवे बहुवचनप्रयोगः व्यर्थः स्यात्। नद्या इत्येव वदेत्। अयि भोः भवतु नदीभिश्च इत्यत्र भवद्भिः किमुच्यते? नदीविशेषवाचक शब्दानां ग्रहणं भवद्भिः क्रियते, परन्तु स्वरूपं शब्दस्याशब्दसंज्ञा इति स्वरूपविधिः कुतो न भवति? नाम नदी शब्देन नदी शब्दस्वरूपस्य ग्रहणं कुतो न भवति? नदी विशेषवाचकानां ग्रहणं कथं भवति इत्युक्तौ इदमेव समाधानं बहुवचननिर्देशादेव न भविष्यति इति। नदीभिः इति बहुवचननिर्देशः अस्ति। यदि तत्रापि नदी शब्दस्वरूपस्यैव ग्रहणं स्यात् नद्या इत्येव वदेत्। नदीभिः इति गुरुनिर्देशः किमर्थः? अतः बहुवचननिर्देशादेव अत्र नदी शब्दस्वरूपस्य ग्रहणं नास्ति, किन्तु नदी विशेषवाचकानां ग्रहणमिति ज्ञायते। एवञ्च कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति न्यायाङ्गीकारे न कोऽपि दोषः। अत एव भाष्यकारैः उक्तं न चेदमकृतं भवति, न चेदम् अनाश्रितं भवति इत्युक्तौ अवश्यम् आश्रितमेव इदम् इति। एवञ्च अवश्यम् आश्रीयते कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति। एवञ्च
यदा अयं न्यायः स्वीक्रियते बहुगणवतुडति संख्या इति सूत्रे संख्याग्रहणम् अवश्यं कर्तव्यम्, अन्यथा कृत्रिमानां बह्वादीनामेव संख्यासंज्ञा स्यात्। संख्याप्रदेशेषु केवलं बह्वादीनामेव ग्रहणं स्यात्, न तु एकादिसंख्यावाचकानाम्। अतः एवं बहुगणवतुडति संख्या इति सूत्रे अवश्यं संख्याग्रहणं कर्तव्यमेव संख्या संप्रत्ययार्थम् इति विषयः इदानीं वर्तते।